हरि बोला हरि बोला हरि बोला अभिष्टाय मनश्चाय विषयानुपसेवते उत्क्रामन्तस्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यदन्तो योगिनश्चैन पश्यन्तात्मानवस्थितं जग्नो प्राकृतात्मानो नञ्यः पश्यन्ति चेतसः कामाविस्पजभूतानि धारयान हमोजसा उष्णामि चौषधि सर्वा सोमभूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणपानस्तमायुक्तः वजमन्यं चतुर्विधः सर्वश्च चाहं हृदि सन्निविष्टो वनस्पति ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव विद्यो वेद्यो मामेव वसन्मूढो जानाति पुरुषोत्तमा स सर्वभि भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रमिदम्।